परागपद्धतिः त्रयोदशी पान्तु वः पद्मनाभस्य पादुकाकेलिपांसवः अहल्यादेहनिर्माण पर्यायपरमाणवः पान्तु वः पद्मनाभस्य पादुकाकेलिपांसवः अहल्यादेहनिर्माण पर्यायपरमाणवः तव सञ्चरणाद्रजो विधूतं यदिदं रङ्गनरेन्द्रपादरक्षे अलमेतदनाविलानि कर्तुं कतकक्षोदयिवाशु मानसानि पुनरुक्तपितामहानुभावाः पुरुषाः केचिदमी पुनन्ति विश्वं मधुवैरिपदारविन्दबन्धोः अपरागास्तव पादुके परागैः अभियुक्तजनो निजार्भकाणां बहुशो रङ्गनरेन्द्रपादरक्षे अवलेपपिशाचमोचनार्थं रजसा लिम्पति तावकेन देहान् शिरसा परिगृह्य लोकपालाः तव रङ्गेश्वरपादुके रजांसि विषमेषु बलेषु दानवानां व्यपनीतान्यशिरस्त्रमाविशन्ति कृतिनः शिरसा समुद्वहन्तः कतिचित् केशवपादुके रजस्ते रजसस्तमसोऽपि दूरभूतं परिपश्यन्ति विशुद्धमेव सत्वम् अधिकं पदमाश्रितोऽपि वेदाः प्रयतो रङ्गधुरीणपादरक्षे अभिवाञ्छति सङ्गमं परागैः अभिजातैस्तव देवि नाभिजातः शुद्धसत्त्ववपुषैव भवत्या पादुके विरजसौ हरिपादौ अस्तु किं पुनरिदं रजसा ते शुद्धसत्त्वमयतामनुजाना तद्रजस्तव तनोति पादुके मानसान्यकठिनानि देहिना प्रस्तरस्य पदवीगतस्य यत् व्याचकारमुनिधर्मदारता रङ्गेशयस्य पुरुषस्य जगद्विभूत्यैः रथ्या परिक्रमविधौ मणिपादरक्षे सीमन्तदेशमनवद्य सरस्वतीदा सिन्दूरयन्ति भवती चरिताः परागाः मान्येन रङ्गनृपतेर्मणिपादरक्षे चूडापदानि रजसा तव भूषयन्तः कालक्रमेण भजतां कमलासनत्वं नाभीसरोजरजसां निवसन्ति मध्ये मातर्मुकुन्दचरणावनितावकीनाः चिन्तावशीकरणचूर्णविशेषकल्पाः सञ्चारपंसुकणिकाः शिरसा वहन्तः विश्वं पुनन्ति पदपद्मपरागलेशैः आयोजितान्यमलधीभिरनन्यलभ्ये पादावनिश्रुतिवधूपटवासकृत्ये त्वत्सञ्चरप्रचलितानि रजांसि शौरेः प्रख्यापयन्ति पदपद्मपरागशोभा मूर्धानमम्बमुरभिन्मणिपादरक्षे येषां कदापि रजसा भवती पुनाति त्वामेव ते सुकृतिनः स्नपयन्ति काले मन्दारदामरजसा मकुटच्युतेन रथ्या विहाररजसा परिधूसराङ्गीं रङ्गेश्वरस्य ललितेषु महोत्सवेषु प्रस्फोटयत्यमनतो मणिपादुके त्वां गौरीपतिः स्वयमिभाजिनपल्लवेन निदीयसां निजपरागनिवेशपूर्वं स्पृष्ट्वा शिरांसि भवती भवरोगभाजा गाढं निपीड्य गरुडध्वजपादरक्षे मानग्रहं शमयतीव परैरसाध्यम्
आपातवल्लभतनोरकुमारयूनः पादावनि प्रविशतो यमुनानिकुञ्जान् आसीदनङ्गसमरात् पुरतः प्रवृत्तः सेनापराग इव ते पदवीपरागः गङ्गापगातटलता गृहमाश्रयन्त्याः पादावनि प्रचलितं पदवीरजस्ते प्रायेण पावनतमं प्रणतस्य शम्भोः उद्धूलनं किमपि नूतनमातनोति अन्ते तदा त्वमविलम्बितमानयन्ती रङ्गाद्भुजङ्गशयनं मणिपादरक्षे कामं निवर्तयितुमर्हसि संज्वरं मे कर्पूरचूर्णपटलैरिव धूलिभिस्ते रङ्गेशपादसह धर्मचरित्वदीयान् मौळौ निवेश्य महितान् पदवीपरागान् सन्तस्त्रिवर्गपदवीमतिलङ्घयन्तोः मौळौ पदं विदधते विबुधेश्वराणां मातस्तदा माधवपादरक्षे त्वयि प्रसक्तं त्वरयोपयान्त्यां परामृशेयं पदवीपरागं प्राणैः प्रयाणाय समुज्जिहानैः तथागता राघवपादरक्षे सम्पश्यमानेषु तपोधनेषु आसीदहल्या तव पांसुलेशैः अपांसुलानां स्वयमग्रगण्या पश्यामि पद्मेक्षणपादरक्षे भवाम्बुधिं पातुमिव प्रवृत्तान् भक्तोपयानत्वरया भवत्याः पर्यस्यमानान् पदवीपरागान् पञ्चायुधीभूषणमेव शौरेः यतस्तवैते मणिपादरक्षे वितन्वते व्याप्तदिशः परागाः शान्तोदयान् शत्रुचमूपरागान् परिणतिमकठोरां प्राप्तया यत्प्रभावात् अलभत शिलया अस्मान् गौतमो धर्मदारान् पुनरुपजनिशङ्का वारकं पादुके तत् प्रशमयति रजस्ते रागयोगं प्रजानां रजनिविगमकाले रामगाथां पठन्तः कुशिकतनयमुख्याः पादुके भावयन्ते उपलशकलसक्तैस्त्वत्परागैरकाण्डे जनितमुनिकळत्रान् दण्डकारण्यभागान् शुभसरणिरजोभिः शोभयन्ती धरित्रीं परिणतिरमणीयान् प्रक्षरन्ती पुमर्थान् भवति भुवनवन्द्या पादुके रङ्गभर्तुः शरणमुपगतानां शाश्वती कामधेनुः पवनतरलितस्ते पादुके रङ्गभर्तुः विहरणसमयेषु व्याप्तविश्वः परागः विषमविषयमवर्त्मव्याकुलानामजस्रं व्यपनयति जनानां वासनारेणुजालम् निष्प्रत्यूहमुपासिषीमहिमं मुहुर्निःशेषदोषच्छिदः नित्यं रङ्गधुरन्धरस्य निगमस्तोमार्चिते पादुके दत्ते मूर्धभिरादिपद्मजनिता तत्तादृशी सन्ततिः यत्सञ्चारपवित्रितक्षितिरजः पङ्क्तिं चतुष्पञ्चशैः रजसा परो रजस्तत् न खलु न लङ्घेत भगवतोऽपि पदं किमुत हृदयं मदीयं भवति यदि नाम पादुके न स्यात् रजसा परजोस्तत् परो रजस्तत् न खलु न लङ्घेत भगवतोऽपि पदं किमुत हृदयं मदीयं भवति यदि नाम पादुके न स्यात् इति श्रीपादुकासहस्रे परागपद्धतिः त्रयोदशी।